आयान्तु मान्यः पठामः तत्र मङ्गलाचरणम् कुर्मः। ॐ विश्वामिदेव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्य नघागुणाः सेव्यतामक्षयो धीरा सश्रियजामृताय च। मन्यः वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य तत्र स्वर्गवर्गं पठन्तः स्मः। अस्य स्वर्गवर्गस्य अस्माकं क्रमे तत्र 31 पाठः गतपाठः प्रवृत्तः अभूत्। तस्मिन् 31 पाठे शम्भोः अष्टचत्वारिंशति नामसु कानिचन नामानि पठितानि तानि उग्रः कपर्दी श्रीकण्ठः शितिकण्ठः कपालभृत् वामदेवो महादेवो विरूपाक्षस्त्रिलोचनः इमानि पठितानि एकेन पद्येन। इदानीं तावत् अस्माकं क्रमे 32 पाठस्य आरम्भः भवति। तत्र अग्रिमं पद्यम् अस्माभिः यत् पठनीयम् अद्य तस्य एकवारं वाचनं कृत्वा अग्रे गच्छेम। तत्र कृशानुरेताः सर्वज्ञो धूर्जटिर्नीललोहितः हरस्मरहरो भर्गः त्र्यम्बकस्त्रिपुरान्तकः इति एतं श्लोकम् अद्य वयं पठामः। तत्र कृशानुरेताः इति दृश्यते प्रथमं पदम्। यथा उपरि एकं पदमागतं कृत्तिवासाः प्रथमाविभक्तेः एकवचनान्त तद्वदेव कृशानुरेताः इत्यपि प्रथमाविभक्तेः एकवचनान्तं रूपं भवति मान्यः। यथा कृत्तिवासाः इत्यत्र कृत्तिवासस् इति सकारान्तः शब्दः तद्वदेव कृशानुरेतस् इत्यत्रापि सकारान्तः शब्दः भवति यस्य पुल्लिङ्गे रूपाणि कृशानुरेताः कृशानुरेतसौ कृशानुरेतसः एवं रूपाणि भवन्ति। किम् अस्य विग्रहरूपेण कथयति ग्रन्थकारः तत् पश्यामः। अत्र द्रष्टुं शक्नुमः कृशानौ रेतः यस्य सः कृशानुरेतः भवति इति। कृशानुः इत्युच्यते तत्र अग्निशब्दस्य पर्यायशब्दः। नाम कृशानुः अर्थात् अग्निः इति। रेतः नाम तेजः। रेतः रेतसि रेतांसि नपुंसकलिङ्गे रेतस् शब्दः भवति। तेजः इत्यत्रापि नपुंसकलिङ्गमेव तेजस् इति शब्दः भवति। तेजः तेजसि तेजांसि परन्तु बहुव्रीहेः अन्यपदार्थप्रधानत्वात् कृशानुरेतस् इति बहुव्रीहिसमासे तत्र रेतस् शब्दः अपि समासे पुल्लिङ्गतां प्राप्नोति। पीतं वस्त्रं यस्य सः पीताम्बरः इति यथा तथा। तत्र कृशानुशब्दः यद्यपि अग्रे आगमिष्यति कृष्यति तनु करोति इति व्युत्पत्तौ उणादिसूत्रेण आनुकप्रत्ययान्तः एषः शब्दः निपात्यते। यथाक्रमम् अग्रे आगमिष्यति तदा विस्तरेण चर्चिष्यामः। एवमेव रेतस् इति शब्दः अपि तत्र रि धातोः तत्र उणादिसूत्रेण असुन् प्रत्ययान्तः साध्यते। सोऽपि शब्दः अग्रे आगमिष्यति। अत्र तु अस्माभिः
कृशानुरेतः इत्यत्र बहुव्रीहि परतया अर्थः ग्राह्यः। कृशानौ अर्थात् अग्नौ रेतः नाम तेजः वर्तते यस्य। हम्म, अत्र सप्तम्यन्तं पूर्वपदं भवति। सप्तमी विशेषणे बहुव्रीहौ इत्यनेन तस्य पूर्वनिपातः भवति। अतः एव ज्ञापकात् व्यधिकरणबहुव्रीहिः एषः इति उच्यते। अ, नाम तत्र शिवस्य तेजः यदि द्रष्टव्यं तर्हि अग्नौ भवति। अग्निः च सर्वत्र भवति। यथा पञ्चभूतानां पञ्चभूतानि वर्तते तद्वत् अग्निः अपि अस्ति। अग्निः सूर्ये अपि अस्ति, पृथिव्यामपि अस्ति, अस्माकं शरीरे अपि अस्ति। तेजोरूपेण विराजमानः यः अग्निः भिन्नभिन्नभेदैः च आख्यायमानः अग्निः जठरानलः यथा भवति तथा। आम्। अ, अन्यापि काचित् व्युत्पत्तिः दृश्यमाना अस्ति। कृशानुः अर्थात् सूतरूपः रेतः अस्य इति। तर्हि अत्र तु किञ्चित् पौराणिकप्रसङ्गः कः नाम सूतरूपः कृशानुः इति उच्यमानः अस्ति। अत्र सूतशब्देन कः ग्राह्यः इति द्रष्टव्यम् अस्मिन् विषये। परन्तु प्रथमा व्युत्पत्तिः तु स्पष्टा अस्ति एव। अग्रिमः शब्दः तत्र दृश्यते। कृशानुरेताः सर्वज्ञः इति। तत्र कथयति सर्वं जानाति यः सः सर्वज्ञः भवति। ईश्वरः सर्वं जानाति। अतः सर्व इति कर्मण्युपपदे ज्ञाधातोः आतोनुपसर्गे कः इत्यनेन सूत्रेण कप् प्रत्ययः भवति। सर्वज्ञा क इति स्थिते आतोलोप इति च इत्यनेन सूत्रेण ज्ञा इत्यत्र विद्यमानस्य आकारस्य लोपः भवति। सर्वज्ञ सर्वज्ञ विभक्तिकार्ये कृते सर्वज्ञः इति रूपं सिद्धं भवति। अत्र उपपदसमासः भवति उपपदमतिम् इत्यनेन। एकक्षणम्। अग्रिमं शब्दं वयं तत्र द्रष्टुं शक्नुमः। धूर्जटिः इति। धूर्जटि इति शब्दविषये किम् उच्यते तत् पश्यामः। धूः अर्थात् भारभूता। धूः धू इति शब्देन प्रकृते किं गृहीतं वर्तते। अधिकभारयुक् तथा गृहीता वर्तते। अथवा अधिकभारयुक्तं किञ्चन वस्तु गृहीतं वर्तते। यद्यपि धूः इति इति एतस्य पदस्य बहवः अर्थाः भवन्ति। यथा रथस्य अग्रभागः, यानमुखं, चक्रस्य मध्ये स्थितः कश्चन भागविशेषः तत्सर्वम् अस्ति। ध्रुव इति धातोः कुबन्तः एषः शब्दः अग्रे पठिष्यते यदा यथाक्रमम् एषः शब्दः आगमिष्यति। धुर् इति वस्तुतः अत्र शब्दः भवति विभक्तिकार्ये कृते। तत्र धूः धुरौ धुरः एवं रूपाणि भवन्ति। तर्हि किमुच्यते धूः अत्रापि बहुव्रीहिः अस्ति। धूः जटिः यस्य इति। हम्म? सः धूर्जटिः भवति इति। तर्हि कः नाम का नाम जटिः स्त्रीलिङ्गे भवति इति चेत् जटा अथवा जटानां समूहविशेषः। तर्हि अस्माकं शिवस्य तु जटाः सन्ति, तस्य तु जटिः वर्तते। अपि च सामान्या जटिः नास्ति, तस्य तु भारयुक्ता जटिः अस्ति। नाम सम्यक् जटानां तत्र शिरसि समूहविशेषः एव अस्ति। पुराणानुसारं तु तासां
जटानां महिमानं पश्यामः चेत् एकम् एकां जटाम् उत्पाट्य क्षिपति चेत् वीरभद्रसदृशः शिवगणः एव उत्पन्नः भवति यः दैत्यानां संहारं करोति। अतः तथा तथा श्रूयते तस्य विषये। अतः शिवः धूर्जटिः भवति। पूर्वपदमत्र धुर् भवति, उत्तरपदं जटि इति भवति। रोरुपधाया दीर्घ इकः एतेन तत्र धुर् इत्यत्र विद्यमानस्य ऊकारस्य दीर्घः भवति। धूर्जटि रोरुपधाया दीर्घ इकः अथवा हलः, एतत् सूत्रद्वयं द्रष्टव्यम्। अनयोः द्वयोः अन्यतरेण क्रियते। तस्य अर्थं पश्यन्तु एकवारम्। अस्तु, जातम्। अग्रिमः शब्दः वर्तते नीललोहितः इति। नीललोहितशब्दविषये कथयति। नीलश्चासौ लोहितश्च, नाम कर्मधारयः आश्रितः। सः नीलः अपि अस्ति, लोहितः अपि अस्ति। नीलः नाम नीलवर्णविशेषः, लोहितः नाम रक्तवर्णविशेषः। तर्हि तत् नीलत्वं, तत् लोहितत्वं च, लोहितं नाम रक्तत्वं शिवे कुत्र कुत्र दृश्यते इति चेत् कथयति कण्ठे जटासु। अतएव नीलकण्ठः इत्यपि एकं नाम भवति खलु। नीलकण्ठः, तेषु नामसु नीलकण्ठः इति पठितः वा कुत्रापि? गिरिर्देवासुविना कीर्तः वामदेव महादेविर्वाक्ष नीललोहितः स्मरः गङ्गाधरं। अत्र न दृश्यते, परन्तु शिवस्य नीलकण्ठः इति नामपि प्रसिद्धम् अस्ति। अतएव वदामि खलु अहं यत् अत्र तु प्रसिद्धानि विशेषणानि तेन सङ्कलितानि कोशग्रन्थे, तानि एव भवितुमर्हन्ति इति न। ततोपि अन्यानि नामानि सन्दर्भानुसारं प्रसङ्गानुसारं कल्पयितुं शक्यन्ते इति। अस्तु अस्तु, अग्रे गच्छामः। आं, किं कथयति, नीलश्चासौ लोहितश्च। तर्हि सा नीलता, सा लोहितता च क्व क्व दृश्यते इति चेत् कण्ठे जटासु च, तस्य कण्ठे अपि दृश्यते, जटासु अपि दृश्यते। कण्ठः तस्य नीलः वर्तते, जटासु तस्य लोहितत्वं दृश्यते। यथा तत्र केचन अ, एकं वर्णविशेषं लिम्पन्ति खलु केशेषु, मेहन्दी इति उच्यते। अ, तादृशं कृत्वा कुर्वन्ति खलु रक्तवर्णविशेषं, बभ्रुरक्तयो कषायवर्णविशेषम् उत्पादयन्ति खलु। अतः तादृशः वर्णः, यद्यपि शिवः तु मेहन्दी न लिम्पति सः तस्य तु स्वाभाव्येन एव अस्ति। हाँ, पार्वती माता कदाचित् लिम्पेत अपि न ज्ञायते। अस्तु हासाय वदामि। आ, नाम पार्वती माता शिवस्य शिरसि लिम्पेत कदाचित् इति ऊहां करोमि अहम्। अस्तु, अग्रे प्रसिद्धा आख्या वर्तते हरः इति। अतएव वदामः वयं हर हर महादेव इति। तर्हि तत्र उभयथा सङ्गतिः भवति। हर इति तस्य नाम अपि अस्ति, अतः सम्बोधनपदमपि तत् स्वीकर्तुं शक्नुमः। हे हर, हे हर, हे महादेव, किमपि नाम अस्माकं शब्दं शृणोतु, प्रार्थनां शृणोतु, तत्र एवम् उच्यते। हर इति क्रियापदमपि स्वीकर्तुं शक्यते। ह्रियहरणे इति धातोः लोट्लकारे मध्यमपुरुषे एकवचने। तर्हि हे महादेव, हर हर अस्माकं दुःखदारिद्र्य पापबुद्ध्यादिप्रवृत्तिं सर्वं हर हर इति, वृत्त्यादिकं सर्वं हर हर इति। अतः उभयतापि तत्र समन्वयनं भवितुमर्हति। अत्र तु वयं नामपदं पठन्तः स्मः, यस्य विग्रहः उक्तः हरति इति। हम्म, नाम हरणं करोति। तर्हि कस्य हरणं करोति? दुष्टानां हरणं करोति, तान् मारयित्वा हत्वा, अथवा अस्मासु अन्तर्निहितानां
दैत्यरूपाणां विकाराणां हरणं करोति यदि वयं श्रद्धाभावेन विश्वासेन तस्याः शिवाख्यायाः शक्तेः सर्वव्यापिकायाः शक्तेः आराधनाम् उपासनां ध्यानं कुर्मः निष्कपटभावेन निस्वार्थभावेन च। अतः अत्र हृधातोः नन्दिग्रहिपचादिभ्यः ल्युणिन्यच इत्यनेन सूत्रेण अचिति प्रत्ययः भवति तस्य अचिति अवशिष्यते हृ अच अच अचः अ धातोः सार्वधातुकारधातुकयोः इत्यनेन गुणः भवति हर हरा विभक्तिकार्ये कृते हरः इति प्रयोगः तत्र सिद्धः भवति। अग्रिमः शब्दः भवति मान्यः स्मरहरः इति। कामदेवस्य नामानि अस्माभिः पूर्वं पठितानि इति स्मरामि अथवा अन्यथा स्मरणम् आगच्छदस्ति। हा पठितानि सन्ति प्रायः षड्विंशे श्लोके वा कुत्रचित् कामदेवस्य नामानि आगतानि। तत्र स्मरः इत्यपि एकं नाम पठितमासीत् भवन्तः स्मरेयुः। तत्र स्मरयति उत्कण्ठयति नाम अन्तः तत्र उत्कण्ठां प्रचोदनां प्रेरणाम् उत्पादयति यः सः कामदेवः स्मरः भवति इति तत्र पठितं। तर्हि तादृशं स्मरमपि हरति एषः अस्माकं शिवः। सः तु वस्तुतः एतं मारयति अपि विनाशयति अपि, परन्तु यदि अ, तत्र गृहस्थ गृहस्थजीवने गृहस्थाश्रमे अथवा आश्रमान्तरे अपि यतः कामः बहुविधः भवति, कस्यापि विषयस्य इच्छा एव कामः। एवं खलु कमुकान्ति इति धातुः खलु तत्र कान्तिः नाम इच्छा। तर्हि यदा सा यदा यदि तु सा इच्छा धर्मजन्या धर्मार्थं च भवति धर्माय च भवति, केवलं धर्मं कर्तुमेव तस्याः इच्छायाः प्रकटनं पूर्तिश्च इति एतावत्तु युज्यते। परन्तु धर्मम् उल्लङ्घ्य यत्र सा इच्छा प्रवर्तमाना वर्तते तादृशी च प्रवृत्तिः सर्वेषु भवति, परन्तु तस्याः प्रवृत्तेः अवरोधः भवेत्। यदा मयि तादृशी प्रवृत्तिः उत्पद्यमाना वर्तते तदा अहं प्रार्थनां कुर्याम्। कस्य? ईश्वरस्य। तदा सः ईश्वरः मम प्रार्थनां श्रुत्वा मम तम् अयुक्तं स्मरभावं हरति, अतः सः स्मरहरः भवति। एवञ्च स्मरं हरति इति विग्रहे स्मर इति कर्मण्युपपदे हृधातोः हरतेरनुद्यमने च इत्यनेन सूत्रेण अच् इति अ, कृत् संज्ञकः प्रत्ययः भवति। स्मर हृ अच् अचः अवशिष्यते। धातोः गुणः सार्वधातुकारधातुकयोः इत्यनेन स च रपरः सन् प्रवर्तते। स्मरहर् स्मरहरा इति प्रयोगः सिद्धः भवति। मन्यः अग्रिमं नाम अग्रिमं विशेषणं दृश्यते भर्गः इति। भर्ग इति एतस्य व्युत्पत्तिं कथयति भर्जते इति। तत्र भृजि भर्जने इति अस्मात् धातोः नन्दिगृहीपचादिभ्यो लुणिन्यचः इत्यनेन तत्र अच् प्रत्ययः क्रियते। भृज पुगन्तलघुपदस्य चैतन्येन लघुपदः गुणः भवति। ऋ स्थाने रपरसन् अर् इति आयाति। भर् भर्ज अ
ततः न्यङ्क्वादिनां च इत्यनेन सूत्रेण कुत्वं भवति जकारस्य स्थाने गकारः भवति भर्ग अ, भर्ग विभक्तिकार्ये कृते भर्गः इति भर्जनं करोति भर्जनं नाम हिंदी भाषायां वदामि चेत् भूनना अर्थात वयं यथा कटाहे अथवा ऋजीषे ऋजीषम अर्थात तवा जिसे बोलते हैं हिंदी में तदुपरि कञ्चन वस्तुविशेषम् अथवा खाद्यपदार्थविशेषम् आदाय तस्य भर्जनं कुर्मः एकः श्लोकः अपि अस्ति खलु तर्जनं भर्जनं सर्वलोकानां तर्जनं भव किमपि एवं स्मरन् अस्मि पूर्णतया न स्मरन् अस्मि भवत्सु कोऽपि जानाति चेत् वक्तुं शक्नोति अस्तु वदामि तद्विनापि अत्र अर्थबोधः भविष्यति तदा वयं किं कुर्मः इदानीं यथा कश्चन अपक्वः पदार्थः अस्ति तो उस कच्चे पदार्थ को तवे पर अथवा कढ़ाई में अथवा किसी बर्तन में रख करके उसे भून लेते हैं तद भर्जनम् इत्युच्यते उदाहरणाय तत्र कार्न् बीजानि भवन्ति खलु तानि पात्रे स्थापयामः पट् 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 एवं जायते तद् भर्जनम् इति भवति अथवा अ, तिलों की चटनी बनानी है हम्म, तिलानाम् उपसेचनं करणीयं तदा वयं तानि तिलानि आदाय आदौ तत्र ऋजीषे अथवा पात्रविशेषे उष्णे पात्रविशेषे संस्थाप्य तेषां तिलानां भर्जनं कुर्मः तेन तस्य पदार्थस्य परिष्कारः भवति एवमेव शिवः अपि भर्जनं करोति सर्वेषाम् अस्माकमपि सर्वेषामपि तर्हि भर्जनं कृत्वा विकाररूपः यः अपक्वांशः अस्मत्सु वर्तते तम् अपक्वांशं विनाशयति अपि च तत्र अस्माकं या परिपक्वता वर्तते कर्मसु परिपक्वता वर्तते ताम् उत्पादयति अतः सः भर्गः भवति शिवः हाँ विजयलक्ष्मी महोदय श्लोकं प्रेषितवती धन्यवादः भर्जनं भवबीजानां तत्रापि स एव अर्थः अस्ति अर्जनं सुखसम्पदा तर्जनं यमदूतानां राम रामेति गर्जनं तर्हि भवबीजानां तत्र अ, भर्जनं भवति यदि वयं राम राम इति उक्त्वा गर्जनं कुर्मः तदा भवबीजानि इमानि एव खलु यस्मिन् भवः नाम संसारः तस्मिन् अत्र वयं यत्र स्मः पुनः आगमनं पुनः गमनं किमर्थम् आगमनं किमर्थं गमनम् अतः सर्वमपि तादृशभवबीजानां भर्जनं भवति नाम परिष्कारः भवति भवबीजानि तु बहूनि सन्ति अस्मिन् लोके हम्म? परन्तु कीदृशानि बीजानि अस्माभिः पोषणीयानि तेषां क्षुपः वृक्षः च निर्मातव्यः कीदृशानि च बीजानि अस्माभिः छेद्यानि नाशनीयानि अथवा न तत्र भोक्तव्यानि तत्सर्वं सः सर्वः अपि विवेकः रामनामगर्जनेन आगच्छति तादृशः एव अस्माकं शिवः अपि यः तत्र भर्जनं करोति कल्पद्रुमकारेण तत्र अपि उत्तमा व्युत्पत्तिः उक्ता अस्ति सः तत्र कथयति भृज्यते कामादिः अनेन इति भर्गः शिवः नाम कामादयः ये वर्तन्ते अस्मासु प्रवृत्तिविशेषाः तेषां भर्जनं करोति नाम परिष्कारं करोति ते कामादयः धर्ममार्गेण क्व अपेक्षिताः तत्रैव प्रवृत्तिः यत्र नापेक्षिताः ततः निवृत्तिः इति भवति यदि वयं शिवस्य तत्र नामसङ्कीर्तनं कुर्मः तर्हि अन्यः अग्रिमं नाम भवति त्र्यम्बकं प्रसिद्धा आख्या वर्तते त्र्यम्बकं यजामहे सुगन्धिं पुष्टिं वर्धनम् इत्यादि मन्त्राः अपि श्रूयन्ते तत्र त्र्यम्बक त्र्यम्बकशब्दस्य व्युत्पत्तिं कथयति तत्र त्रीणि अम्बकानि यस्य एकक्षणम्
त्र्यम्बकं एतत् जातं खलु त्रिपुरा त्र्यम्बक त्रिपुरा धूर्जटिः एतत् तु सर्वं जातं। त्र्यम्बकः तदनन्तरं त्रिपुरान्तकः अन्तिमः शब्दः। अस्तु एकक्षणं वयं त्र्यम्बकविषये विचारयन्तः स्मः। तत्र कथयति त्रीणि अम्बकानि। अम्बकशब्दः मान्यः नयनार्थे प्रयुज्यते। एकः विग्रहः एवं कृतः त्रीणि अम्बकानि यस्य इति बहुव्रीहिपरतया त्रिषु अम्बकं यस्य इति नाम त्रिषु अपि लोकेषु अत्र त्रिशब्देन बहवः अर्थाः गृहीतुं शक्याः। यथा अग्रे वदन्नपि अस्ति त्रयाणां लोकानाम् इति नाम त्रिषु लोकेषु अम्बकं नाम दृष्टिः यस्य अपि च एकक्षणं क्षन्तव्यः। हा तर्हि त्रीणि अम्बकानि नाम त्रीणि नेत्राणि सन्ति तस्य। नेत्रद्वयं तु सर्वेषां भवति एव यथा स्मदादीनां सन्ति। तस्य आज्ञाचक्रे अपि एकं नेत्रं भवति। प्रलयकालादौ एव यस्य उद्घाटनं कृत्वा अति कुपितः सन् सः ईश्वरः यदा संहारपरः भवति तदा तस्य उद्घाटनं भवति इति श्रूयते। अतः सः त्र्यम्बकः भवति। अपि च त्रिषु लोकेषु स्थूलरूपेण सर्वमपि ब्रह्माण्डं त्रिषु लोकेषु विभज्यते। तत्र सर्वत्रापि तस्य दृष्टिः वर्तते यद्यपि अन्येपि लोकाः सन्ति यथा सप्तपाताललोकाः सप्त ऊर्ध्वलोकाः भूभुवः स्वः इत्यादयः महाजनः तपः सत्यम् इत्यादिकं परन्तु सामान्यतया त्रिषु लोकेषु तत्र प्रसिद्धिः उच्यते तत्र सर्वमपि अन्तर्भवति इति। तर्हि तेषु तत्र अम्बकं नाम नयनं नाम दृष्टिः वर्तते तस्य इति तत्र बहुव्रीहि समासद्वारा अत्र निर्वाहः क्रियते। अम्बकम् इति शब्दः नेत्रार्थे अग्रे आगमिष्यति। तत्र अम्ब इति धातुः णुल् प्रत्ययान्तः इति एषः शब्दः सिद्ध्यति यदा आगमिष्यति तदा द्रक्ष्यामः। अबि धातुः भवति इति प्रायः तस्य नुमागमेन अम्ब इति भवति ततः णुल् प्रत्यये अम्बकम् इति सिद्धं भवति। एका अन्यापि व्युत्पत्तिः अस्ति त्रयाणां लोकानाम् अम्बकः पिता अम्बकशब्दः पित्रार्थे अपि दृश्यते। अतः एवमपि व्युत्पत्तिः सम्भवति। त्रीन् वेदान् अम्बते नाम शब्दायते अतएव वेदः ईश्वरस्य श्वासरूपः इत्युच्यते खलु नाम त्रीन् वेदान् यः शब्दायते नाम शब्दरूपाः वेदाः यस्य मुखान् निसृताः अथवा तस्य मुखात् शब्दायमानाः भवन्ति अतः अपि सः त्र्यम्बकः वर्तते। अभिशब्दे कर्मण्यण संज्ञायाम् एवं च बह्व्यः व्युत्पत्तयः उक्ताः वर्तन्ते। त्रिषु लोकेषु कालेषु वा अम्बः अम्बः शब्दार्थे अपि अस्ति। शब्दः स च वेदलक्षणः यस्य सः अपि अम्बः भवति। हम्म? त्रयः अकार उकार मकाराः अम्बाः शब्दाः वाचकाः यस्य पश्यन्तु अम्ब शब्दः एतेषां त्रयाणाम् अर्थे अपि प्रयुज्यते अकारार्थे उकारार्थे मकारार्थे गतपाठे अपि चर्चा कृता आसीत्। अम्बाः ते वाचकाः यस्य नाम अत्रापि सः एव ध्वनिः अस्ति पश्यन्तु नाम त्र्यम्बकशब्दस्य अयमपि अर्थः अस्ति यत् ॐ इति यस्य नाम अस्ति सः अपि त्र्यम्बकः भवति। तर्हि तिस्रः अम्बाः पश्यन्तु अम्बाः नाम मातरः द्यौः नाम द्युलोकः भूः नाम भूलोकः आपः नाम जलम् द्यौर्भूम्यापो यस्य इति तु भारतं न इति तु भारतं नाम भारतदेशस्यापि एकं विशेषणम् इति भवितुमर्हति नाम भारतमपि त्र्यम्बकम् अस्ति कथं यत् तस्य तिस्रः अम्बाः नाम मातरः वर्तन्ते द्युलोकः भूलोकः अब् अप् अब्लोकः च नाम जल जलम् इति अप् शब्दः पकारान्तः जलार्थे प्रयुज्यते परन्तु तत्र शिवार्थः न गच्छेत् तत्र भारतार्थः गच्छति इति एषः कथयन् अस्ति। अस्तु वयं तु शिवार्थं पुरस्कृत्य चिन्तनं कुर्वन्तः स्मः। मन्यः एकक्षणं हरिः ओम्।
हाँ जी। अ, अ, ओ, आम् श्रूयते खलु मान्यः? श्रूयते महोदय। आम् क्षन्तव्यम्। श्रूयते एव। क्षन्तव्यम् मध्ये पितुः दूरवाणी आगता अतः तस्य कृते उक्तवान्। आम् इदानीं तत्र त्रिपुरान्तकः इति अन्तिमः शब्दः अद्यतनश्लोकस्य कथं व्युत्पत्तिः उच्यते? त्रयाणां धातूनां पुराणि। पुरं पुरे पुराणि। त्रयाणां पुराणि त्रिपुराणि। षष्ठी तत्पुरुषः स्वीकृतः दृश्यते। त्रयः धातवः अत्र के तत्तु द्रष्टव्यं। पश्यामः पठामः एकवारं। ते त्रयाणां केषां ते त्रिसङ्ख्याकान् काः के ते धातवः। त्रयाणां पुराणि त्रिपुराणि। तेषाम् अन्तकः। अन्तकः नाम विनाशकः इति अर्थः पूर्वं यमनामसु पठितः अस्माभिः। यः विनाशं करोति सः कोऽपि अन्तकः भवितुमर्हति। अतः त्रिपुराणाम् अन्तकः। षष्ठी तत्पुरुष गर्भषष्ठी तत्पुरुष समासः अत्र अस्ति। कथं? त्रयाणां पुराणि त्रिपुराणि इति आदौ षष्ठी तत्पुरुष समासः कृतः। त्रिपुराणाम् अन्तकः इति पुनः षष्ठी तत्पुरुष समासः एव कृतः। नाम षष्ठी तत्पुरुष समासस्य गर्भे षष्ठी तत्पुरुष समासः एव अस्ति। अतः षष्ठी तत्पुरुष समास गर्भषष्ठी तत्पुरुष समासः अत्र भवति इति भावः। एवं आश्रयेम यदि अग्रे किं कथयति? त्र्यवयवं पुरं त्रिपुरम्। एषः उत्तरपदलोपी समासः अस्ति। नाम पुरं नाम नगरम् अथवा नगरी। पूः पुरौ पुरः एवमपि रूपाणि भवन्ति। तत्र पुरशब्दः रेफान्तः। पुरं पुरे पुराणि इति अपि रूपाणि भवन्ति। अत्र पुरशब्दः अकारान्तः नपुंसकलिङ्गे। तर्हि त्र्यवयवं पुरं त्रिपुरम्। नाम तादृशं पुरं यस्य त्रयः अवयवाः भवन्ति। हम्म। यथा शाकप्रियः पार्थिवः शाकपार्थिवः तत्र इति उत्तरपदस्य लोपः भवति। शाकपार्थिवादीनां सिद्धये उत्तरपदलोपस्योपसङ्ख्यानम् इति अस्ति वार्तिकम्। तेन उत्तरपदलोपि समासाः सिद्ध्यन्ति। क्वचित् बहुव्रीहौ अपि उत्तरपदलोपं भवति। यथा अविद्यमानः पुत्रः यस्य सः अपुत्रः प्रपतितः पर्णः प्रपत्रः प्रपतितः पर्णः प्रपर्णः इत्यादयः तत्रापि साध्यन्ते। परन्तु एषः उत्तरपदलोपी समासः तत्पुरुषः वर्तते। तर्हि त्र्यवयवं पुरं त्रिपुरम् अत्र अवयव इति उत्तरपदस्य लोपः भवति। अतः त्रिपुरम् इति सिद्ध्यति। तस्य अन्तकः नाम तस्य विनाशकः। नाम संहारं यदा करोति तदा लोकत्रयस्यापि नाशं करोति इति भावः। एतत् सर्वमपि अखिलं पूरमेव अस्ति। नाम एकप्रकारेण त्रिलोकी या वर्तते सा अत्र त्रिपुरशब्देन स्वीकर्तुं शक्यते। अग्रे कथयति त्रयाणां पुराणां समाहारः। नाम त्रिपुरमेतस्य प्रकारान्तरेणापि व्युत्पत्तिः वक्तुं शक्यते। त्रयाणां पुराणां समाहारः त्रिपुरं तदपि भवति। तर्हि अकारान्तोत्तरपदो दिगुः स्त्रियामिष्टः इति एकं वार्तिकम् अस्ति। यथा त्रयाणां लोकानां समाहारः त्रिलोकी इति भवति। तर्हि तद्वत् त्रयाणां पुराणां समाहारः त्रिपुरी इति कुतः न उच्यते इति चेत् पात्राद्यन्तान्न इति एकम् अपवादवार्तिकम् अस्ति। नाम पात्रादिगणे पठितेभ्यः शब्देभ्यः नपुंसकलिङ्गता एव भवति स्त्रीलिङ्गता न भवति। ओहो एतत्तु खण्डनम् अस्ति। अस्तु अस्तु इति तत्र अस्तु खण्डने मण्डने सद्यः न पतामः वयं। सद्यः तर्हि एषा एव व्युत्पत्तिः अस्ति। त्रयाणां धातूनां पुराणां नाम त्रिधातवः ये वर्तन्ते तेषाम् अन्तकः नाम विनाशकः। अत्र द्रष्टव्यं त्रिधातवः के विवक्षिताः। भवन्तः जानन्ति चेत् वदेयुः अन्यथा द्रष्टव्यं कुत्रचित् अस्मिन् विषये एकक्षणं कल्पद्रुमकारं पश्यामः वा। त्रिपुरान्तकः सः किं कथयति त्रिपुरस्य अन्तकः इति कथयति।
लाङ्गडीशम् अथालोकस्य तदग्रवस्तु अत्रापि त्रिधातूनां विषये तथा न दत्तम्। हाँ हाँ अस्ति अस्ति एकं त्रिधातुशब्दः एव अस्ति। त्रीन् धर्मार्थकामान् दधाति। त्रिधातु नाम धारयति, सः तु गणेशस्य नाम एकं दत्तं वर्तते। परन्तु यद्यपि धातवः तु तत्र बहवः भवन्ति, परन्तु प्रकृते सत्त्वरजस्तमांसि तु गुणाः भवन्ति खलु, ते तु धातवः न भवन्ति। द्रष्टव्यम् अस्मिन् विषये। भवन्तः कदाचित् पश्चात् जानीयुः तर्हि वदन्तु, मामपि सूचयन्तु। सद्य अन्या व्युत्पत्तिः तु अस्ति एव, नाम तत्र त्र्यवयवं पुरं, त्रिपुरम् एवमपि तत्र स्वीकर्तुं शक्यते। तत्र अहं चिन्तयामि त्रयः लोकाः ये भवन्ति तत् अत्र त्रिपुरम् इत्यनेन विवक्षिताः। तेषाम् अन्तकः नाम विनाशकः संहारकः अपि सः अस्ति, अतः सः त्रिपुरान्तकः इति उच्यते इति अस्ति मान्यः। एवञ्च अद्यतनं पदं सम्पन्नतां गतम्। अग्रिमं क्षन्तव्यं पद्यं सम्पन्नतां गतम्। अग्रिमं पद्यमादाय वयम् अग्रिमकक्षायां मेलिष्यामः। गङ्गाधरोऽन्धकरिपुः इत्यादिकम्। अद्यतनपाठे भवतां कोऽपि प्रश्नः यदि तर्हि पृच्छन्तु। अ, गतपाठसम्बद्धान् प्रश्नान् अहं समूहे वदिष्यामि यथा कालम्। अद्यतनपाठविषये कोऽपि प्रश्नः अस्ति यदि वदन्तु, अन्यथा मङ्गलं कृत्वा संहरणं कुर्मः। महोदय महोदय आम्। अद्य महोदय अत्र कोशकार उक्ताः महोदय आम्। यथा त्रिपुर त्र्यम्बकम् महोदय अम्बकम् इति नयनम् हम्म। गतवर्गे अपि महोदय वयं त्रिलोचनम् इति समान पठितवन्तः स्मः। समानः एव। महोदय त्रिलोचन इति भिन्नार्थे प्रयुज्यते त्र्यम्बकम् इति भिन्नार्थे प्रयुज्यते। समानार्थः अपि भवितुम् अर्हति, भिन्नाः अस्तु अर्थाः अपि अस्माभिः व्याख्यायां दृष्टाः एव। हा अस्तु महोदय महोदय गतवर्गे वयं पठितवन्तः महोदय त्रयः वेदा वर्ण अकार उकार मकार वा लोचनानि यस्मिन् वा हाँ। अद्यतन महोदय वयं भिन्नरीत्या अ, त्र्यम्बकम् इति शब्दस्य पठितवन्तः महोदय। हाँ भेदः भवितुम् अर्हति, तादृशी अपि एका व्युत्पत्तिः आगता खलु त्र्यम्बकशब्दस्य। अद्यतन अकार महोदय अकार उकार मकाराः अम्बाः नाम शब्दाः, समानता एव वर्तते, तथा भेदः नास्ति। समान अम्बशब्दः अत्र शब्दार्थे स्वीकृतः तावत्। यदि तथा व्युत्पत्तिः स्वीकरणीया तर्हि तथापि अर्थसमानता आयाति। इत्युक्ते महोदय अकार उकार मकार अम्बा शब्द वाचका वा इत्युक्ते यस्य नाम ओम इति अस्ति वाचकाः सन्ति कस्य? शिवस्य। नाम ओम् इति वाचकम् अस्ति, ओम् इत्यत्र अ उ म इति भवति। सा शिवस्य वाचकम् अस्ति। हा एतद् दर्शितमासीत् खलु मया गते पाठे। एतत् शिवस्य वाचकं भवति। अतएव किमुक्तमत्र वाचकाः इति। हा शब्दाः वाचकाः यस्य, यस्य नाम यम् एते वदन्ति, यस्य विषये एते कथयन्ति। अतएव योगदर्शने एकं सूत्रम् अस्ति। योगदर्शने आदौ ईश्वरस्य रूपं कथ्यते, डेफिनेशन् कथ्यते, हू इस् द गाड्। तत्र एकं सूत्रमस्ति, क्लेशकर्मविपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः इति। कि जो क्लेश कर्म और इत्यादि भौतिक सुख दुख इत्यादियों से जो अपरामृष्ट है, उसमें जो संश्लिष्ट नहीं है, वह ईश्वर है। अनुक्षणमेव तत्र अग्रे उच्यते, नाम तस्य ईश्वरस्य नाम किम् अस्ति तर्हि। तर्हि योगदर्शने उच्यते तस्य वाचकः प्रणवः। प्रणवः नाम ओम, कि उस ईश्वर का वाचक वो प्रणव है, अ उम। तदेव अत्र उक्तमस्ति वाचकाः इति। पुनः कथं तस्य ईश्वरस्य ध्यानं करणीयं, नाम कथं तस्य तं प्रति वयं
मेडिटेशन् कृत्वा गन्तुं शक्नुमः इति चेत् तज्जपस्तदर्थभावनम् इति अग्रिमं सूत्रं तत्र योगदर्शने, कि इस ओम का जाप करता चल और उस ईश्वर के गुण धर्मों का चिंतन करता चल, तदनन्तरं भवान् समाधौ मन्दं मन्दम् अग्रे गमिष्यति, एवं भावः अस्ति। अस्तु महोदय। महोदय गतपाठे महोदय एकं शब्द वयं व्युत्पत्ति पठितं महोदय, उग्र। तत् तत्र महोदय उच्च इति धातु उच्यति इति अ, अ, हा, गतपाठविषयकं सर्वमपि प्रश्नं समूहे कृपया स्थापयतु, वदिष्यामि। केवल केवल महोदय मम प्रश्नः अस्ति महोदय, उच्यति इति को अर्थः महोदय? तावदेव। तत्र क्रुधः संबध्यते, मतलब कि उच्यति मतलब क्रुध्यति, कूप्यति, कोप के साथ जिसका संबंध एक विशेष, अत्र पश्यतु उच्यति क्रुधः संबध्यते इति उग्रः। उच्यति इत्युक्ते महोदय सम्बध्यते, नो चेत् महोदय अर्थ केवल। अर्थपरतया सः अर्थः उक्तः अस्ति, नाम भावः कः अस्ति इति तत्र उक्तं वर्तते। उच्यति नाम कुप्यति इत्यपि भवितुम् अर्हति। वस्तुतः साक्षात् अर्थः नास्ति, उच्यति समवाये, उच्च समवाये इति धातुः अस्ति खलु अत्र। हाँ तर्हि आं महोदय। समवायः इत्यस्य तु भिन्नः अर्थः भवति। तर्हि सत्यं महोदय। नाम कोपस्य तस्मिन् समवायविशेषः नाम एकः सम्बन्धविशेषः अस्ति, अतः सः उग्रः। एवम् अस्तु अत्र अस्तु। परम्परया अर्थः ग्राह्यः। अस्तु अस्तु महोदय, धन्यवादः महोदय, अस्तु धन्यवादः। अस्तु। अन्यः कोऽपि प्रश्नः मान्यः? आम्, तर्हि मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि परासु वा, यद्भद्रं तन्न आसु वा, यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः, सेव्यतामक्षयो धीराः सर्षिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य स्वर्गवर्गस्य अस्माकं क्रमे 32 एष पाठः सम्पन्नतां गतः। अग्रिमकक्षायां वयम् अग्रिमं पद्यमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः श्रुत धन्यवादः महोदय।